सुस्वागतम ईश्वर की ओर नामनी चैनले। अद्य अहम ध्यानस्य प्रायोगिक प्रथम चरणस्य विधिं कथयामि, कथयितुमिच्छामि। प्रथमं सुखासने उपविश्य स्वाक्षि उन्मीलितं ईश्वरस्य प्रार्थनां कुरु। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अज्ञानान्तिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुः उन्मीलितं येन तस्मै श्री गुरुवे नमः। तदनन्तरं शिरः ग्रीवायां उचितम् आसनं कृत्वा प्रार्थनां कृत्वा बाह्यचक्षु उन्मीलितम् अंतर्चक्षु माध्यमेन अंतराकाशे दृश्यं कुरु। प्रथमं श्वास प्रश्वास पूर्वक श्वासस्य पूर्ण रूपेण अंतः गमनम बहिर्गमनम निर्वात पूर्वकेण स्वचालितं कुरु। तदनन्तरं अंतराकाशे पश्यतु। शरीरः शान्तं, विचारं शान्तं कुरु। अंतराकाशे ध्यानं कुरु। अंतराकाशस्य वर्णम् अरुणवर्णं शनैः शनैः श्वेतवर्णे परिवर्तिताः। त्वं शान्तरूपेण तिष्ठतु, न प्रयासं कुरु। ध्यानस्य अर्थम इदं यत् निष्काम भावेन निर्वाध भावेन प्रयासरहितं शान्तचित्तं तिष्ठतु। न कोऽपि अन्य भय न कोऽपि अन्य प्रसन्नताया भावम् आयाति अंतर्मने। निर्विचारं भूत्वा शान्तरूपेण तिष्ठतु। अंतराकाशे पश्यतु।
अंतराकाशे असीम अनंत आकाशः इति घटाकाशम् इति कथ्यते। अस्मिन् अंतराकाशे स्व आत्मरूपस्य दर्शनं संभवम्, स्व परमात्मरूपस्य दर्शनम् अनुभूतिं संभवम् च। अतः अंतराकाशे पश्यतु। शनैः शनैः अंतराकाशस्य मध्ये एकः लघु चक्रस्य रूपे स्वरूपस्य परिवर्तनं दृश्यमाणं भवति। परन्तु केवलं निरीक्षणार्थम् अहं निरीक्षकः, न केवलं प्रयासं। पश्यतु पश्यतु पश्यतु, न कोऽपि विचारः, न कोऽपि अंतर्मने भावना, शांत भाव, शांत भावेन तिष्ठतु। शरीरस्य भावः समाप्तः, मनस्य भावः समाप्तः। मनः श्वास प्रश्वास रूपे स्थिरं कुरु। दृश्यः अंतर्चक्षु दृश्यः घटाकाशे प्रकाशे अवलोकयन्तु। इदं तव कर्तव्यः, न कोऽपि अन्यः प्रयासः। यं मार्गं ध्यानः, यं मार्गः केवलं धारणा, यं मार्गं केवलं समाधि। शनैः शनैः स्वरूपस्य दर्शनं संभवम्। अहं जानामि यत् मम स्वरूपः प्रकाशरूपः, मम स्वरूपः आलोकस्वरूपः, मम स्वरूपः सच्चिदानन्दः, मम स्वरूपः अंतर्ज्योतिः। अतः स्वस्वरूपस्य भानं कुरु। न तव स्वरूपः शरीरं, न तव स्वरूपं मनः। मनस्य माध्यमेन अंतर्मने शनैः शनैः अंतर्गमनं कुरु। अंतर आकाशे स्वरूपस्य दर्शनं कुरु। अस्मिन् समये अहं प्रकृतिस्वरूपस्य दर्शनं करोमि। भौतिकरूपेण अहं समाप्तम्, आध्यात्मिकरूपेण अहं स्थितम्। परम शांतं, परम शांतिस्वरूपम् अनुभवामि। न कोऽपि बाह्य विघ्नः, न कोऽपि बाह्य विचारः। अहं शान्तस्वरूपेण स्वरूपे स्थितम् अस्मि। स्वरूपस्य दर्शनं करोमि।
मम स्वरूपः प्रकाशस्वरूपम्, मम स्वरूपः आनन्दस्वरूपम्, मम स्वरूपः प्रेमस्वरूपम्, मम स्वरूपः परमानन्दस्वरूपम्, ब्रह्मानन्दस्वरूपम्। अहं स्वरूपे स्वबोधे स्थितम्, अहं द्रष्टा साक्षिरूपेण स्थितम् अस्मि। दृश्यः मम समक्षे उपस्थितम् अस्ति। अंतराकाशे दृश्यस्य साक्षी अहम्। स्वरूपे स्थितो भूत्वा मम निर्देशनस्य पालनं कुरु। यावत् अहं निर्देशयामि तावत् त्वं सुस्थिरो भव। प्रतिदिनं अस्य अभ्यासं कुरु। अर्धघड़ी, पूर्णघड़ी। समयस्य उपलब्धि अनुसारेण प्रातःकाले, सायंकाले, यात्रायां, कार्यालये, यदा समयस्य उपलब्धिः भवत् सम्भवं तथा ध्यानस्य अभ्यासं कुरु। शास्त्राणां कथ्यते जीवनस्य महत्वपूर्ण अवसर ध्यानः। ध्यानावस्थायां व्यतीत समयस्य लघु एकत्रीकरणं ही केवलं जीवनः। जीवनस्य बहूनि वर्षाणि व्यतीतानि सांसारिक कार्ये अस्य महत्वं नास्ति। ईश्वरस्य आराधने जीवनस्य दिवस, मास, क्षण, घटिपल व्यतीते तस्य महत्वः, न अन्य समयस्य महत्वः। व्यर्थे व्यतीतानि जन्म जन्मान्तराणि, व्यर्थे व्यतीतानि अस्य जन्मस्य बहूनि समयान्तरालः। स्व मुख्य लक्ष्य मोक्षस्य प्रथमचरणे ध्यानस्य अभ्यासम् आवश्यकम्। बिना ध्यानस्य अनुभवे अहं न ईश्वरस्य अनुभूतिं संभवम्। अतः अस्य अभ्यासं कुरु। ध्यानस्य अंतिम भागे अद्य स्वहस्तं स्पर्शं कुरु। स्वमुखे अक्षि हस्तं स्पर्शं कुरु। शनैः शनैः चक्षुः उन्मीलितः भौतिक रूपेण। परमात्मस्य धन्यवादं कुरु। हे ईश्वर, तव कृपा प्रसादात् परम सौभाग्येन अहम् अस्य ध्यानस्य अभ्यासं कर्तुं संभवम्। तव कृपा प्रसादात् मोक्षस्य उपलब्धिम् आवश्यकम्।
कृपां कुरु, कृपां कुरु, कृपां कुरु। अहम ईश्वरस्य शरणम्, अहम ईश्वरस्य शरणम्, अहम ईश्वरस्य शरणम्। कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना भानुका स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणेति समर्पयामि। अग्रिम अवसरे अग्रिम भागे ध्यानस्य द्वितीय स्तरे अहं ध्यानस्य द्वितीय स्तरस्य चर्चां करिष्यामि। तावत् सर्वे जनाः ईश्वरोन्मुखाः सज्जनाः अस्य अभ्यासं कुरु। मम टिप्पणी भागे कोऽपि समस्यां निराकरणार्थे लिखतु, प्रश्नं पृच्छतु। अहं प्रयासं करोमि यत् तव मार्गदर्शनम् अथेति। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्।